നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी मराठा साम्राज्य स्थापकस्य छत्रपति शिवाजी महाराजस्य प्रतिमा इस्राയേൽ राष्ट्रे स्थापयितुं पद्धतिं प्रख्याप्य मुम्बै इस्राയേൽ कौन्सिलेट् जनरल भारतदेशे वर्तमानानाम् इस्राയേൽ बेने जूतविभागानां कृते तत्काले मराठा सैन्येन कृतम् ऐतिहासिकं सम्बन्धं स्मृत्वा एव एषः निर्णयः समभवत् इति ज्ञायते। शिवाजी महाराजस्य शिवराज्याभिषेक इति पट्टाभिषेकवार्षिकदिनम् अनुबन्ध्य एव ईदृश अभिमानप्रख्यापनम् अभवत्। 50-300 वर्षेभ्यः पूर्वं 47-600 वर्षे जून् मासस्य 6 दिने एव शिवाजी महाराजस्य पट्टाभिषेकम् आसीत्। तत्काले तत्रस्थान् जूतविभागान् संरक्षितुं नृपोऽयं प्रत्येकं जाग्रत्तां कृतवान् आसीत्। अस्य उपकारस्मरणार्थमेव एषः निर्णयः इति ज्ञायते। वार्तामिमाम् अभिमानकरम् ऐतिहासिकपरं च इति महाराष्ट्र मुख्यमंत्री श्री देवेंद्र फडणवीस एक्स माध्यमद्वारा निवेदयति स्म। पञ्चमशताब्दस्य मद्यनिरोधननियमान् विरुध्य लक्षद्वीप इति केन्द्रप्रशासनदेशे नियन्त्रितमद्यविक्रयस्य अनुमतिं दत्त्वा केन्द्रसर्वकारः निर्णयः अदात्। 1989 वर्षे लक्षद्वीपसमूहे कृतसम्पूर्णमद्यनिरोधननियमः एव अनेन असाधुताम् अभवत्। अस्य निर्णयस्य पश्चात्तले लक्षद्वीपदेशे मद्योत्पादनं, मद्यस्य क्रयविक्रयम्, आयातनिर्यातम्, उपभोगेषु अनुज्ञापत्रश्च प्रदातुं विशेषनिर्णयः सम्भावितः। सर्वकारेण नियन्त्रित महानगरपालिकासङ्घेभ्यः मद्य आयाते अल्पश विक्रये च अनुमतिम् एतद्वारा लभेत। एनं निर्णयं विरुध्य लक्षद्वीप सामूहिक राजनैतिक धर्मसङ्घाः प्रक्षोभपद्धतिः आविष्क्रियन्ते। वर्धित मद्यकरः एव उपभोक्तॄणां कृते करोति च। भारतविदेशमद्यस्य आयातविदेशमद्यस्य च 4% करः एव दातव्यः। इत्थं लडाख् इति केन्द्रशासनप्रदेशेऽपि मद्यनिरोधनस्य असाधुताम् अकरोत् च। धन्यवादः।